अधुना अस्माभिः एतावत्पर्यन्तं सूत्रव्याख्यानं कृतं। ततो मनोजवित्तं विकरणभावः प्रधानजयश्च। इंद्रियजयम् अभिधाय अन्तःकरणजयमाह। सप्तपुरुषान्यताख्याति मात्रस्य सर्वभावाधिष्ठातृत्वं सर्वज्ञातृत्वं च इत्यतः आरब्धव्यम्। एकोनपञ्चाशत्तमं सूत्रं। सप्तपुरुषान्यताख्याति मात्रस्य सर्वभावाधिष्ठातृत्वं सर्वज्ञातृत्वं च। अन्तःकरणजयः कथं भवति इति कथयति। एतावत्पर्यन्तम् इन्द्रियजयविषये उक्तम्, अन्तःकरणजयविषये अस्मिन् सूत्रे प्रतिपाद्यते। तस्मिन् बुद्धेः सात्विके परिणामे कृतसंयमस्य, एवञ्च बुद्धेः यः सात्विकः परिणामः प्रकाशरूपः, तत्र धारणायां ध्यानसमाधीनां करणेन या सत्त्वपुरुषयोः उत्पद्यते विवेकख्यातिः, अन्यता ख्यातिर्नाम विवेकख्यातिः, अन्यत्वं भिन्नत्वं विवेकः, अन्यथा ख्यातिः इति अर्थः तत्र। कदाचित् जनाः अन्यथा पठन्ति सत्त्वपुरुष अन्यताख्यातिः, भ्रमेण अन्यथाख्यातिः इति न पठनीयम्। अन्यताख्यातिर्नाम अन्यत्वं नाम भिन्नत्वं, भिन्नत्वं नाम विवेकः, विवेकख्यातिः इत्यर्थः। एवञ्च सत्त्वपुरुषयोः विवेकख्यातिमात्रस्य सर्वभावाधिष्ठातृत्वं सर्वज्ञातृत्वञ्च इति सूत्रार्थः। एवञ्च सत्त्वपुरुषयोः विवेकख्यातिः उत्पद्यते। एवञ्च गुणानां कर्तृत्वाभिमानशिथिलीभावरूपा विवेकख्यातिः, अर्थात् त्रिगुणानां कर्तृत्वाभिमानं अभिमानः भवति, यथा त्रिगुणाः एव कर्तृत्वं भजन्ते, अतः त्रिगुणाः एव यदा सत्त्वरजस्तमोगुणाः एव वैषम्यं प्राप्य परिणमन्ते, अर्थात् कार्याणि कारयन्ति, तस्मात् तेषाम् इदानीं वैषम्यावस्था यथा यथा गच्छति, यथा यथा ते साम्यावस्थां प्राप्नुवन्ति, तदानीं कर्तृत्वाभिमानः शिथिलीभूतः भवति, शनैः शनैः तत्र कर्तृत्वं गच्छति। तन्माहात्म्यात् तत्रैव स्थितस्य योगिनः एवञ्च विवेकख्यातौ यः योगी तिष्ठति, अर्थात् तत्रैव कृतसंयमः भवति, तदानीं तस्य योगिनः सर्वाधिष्ठातृत्वं सर्वज्ञातृत्वं च समाधिः भवति। सर्वाधिष्ठातृत्वं सः प्राप्नोति। अधिष्ठातृत्वं नाम यथा गृहे स्वामी सर्वाधिष्ठाता भवति, सर्वेषु पदार्थेषु, सर्वेषु कार्येषु, सर्वेषु वस्तुषु, सर्वासु अवस्थासु तस्य अधिष्ठातृत्वं भवति, स्वामित्वं भवति। तथा योगिनः अपि सर्वाधिष्ठातृत्वं प्राप्यते, सर्वज्ञातृत्वं च प्राप्यते, यथा गृहस्वामी सर्वं जानाति, सर्वेषु अधिकारं च प्राप्नोति, तथा सर्वेषां गुणपरिणामानां भावानां, गुणपरिणामभूतानां भावानां स्वामिवद् आक्रमणं सर्वाधिष्ठातृत्वं, स्वामिवत् व्याप्यस्थितिः, यदा सर्वं व्याप्य तिष्ठति सर्वाधिष्ठाता भवति, सर्वभावाधिष्ठातृत्वं भवति, भावानाम् उपरि तस्य अधिकारः भवति इत्यर्थः। गुणपरिणामभूतानां भावानाम् उपरि तस्य अधिकारः भवति इत्यर्थः। एवञ्च
सर्वपदार्थानोपि तस्य अधिकारः भवति सर्वाधिष्ठातृत्वं तेन सप्तेन रूपेण तस्य भवति तेषामेव च शान्तोदित अव्यपदेश्य धर्मित्वेन अवस्थितानां यथावत् विवेकज्ञानं सर्वज्ञातृत्वं तेषामेव गुणपरिणामभूतानां भावानां शान्तोदित अव्यपदेश्य धर्मित्वेन पूर्वोक्तम् अस्माभिः अतिक्रांत धर्मीयः भवति सः शान्तः इत्युच्यते वर्तमानः धर्मी उदितः इत्युच्यते अन्यः धर्मी अव्यपदेश्यः इत्युच्यते एवञ्च शान्तोदित अव्यपदेश्य धर्मित्वेन अवस्थितानां एतेषां विवेकज्ञानं यद्भवति तदेव विवेकख्यातिः या भवति सर्वज्ञत्वं सर्वज्ञातृत्वं नाम जानाति इत्यस्य कोऽर्थः तस्य स्वभावादिकं स्वरूपादिकं स्पष्टतया विविच्य जानाति इत्यर्थः विविच्य जानाति इत्यर्थः विवेकज्ञानमेव विविच्य ज्ञानम् येषाञ्च अस्मिन् शास्त्रे परस्यां वशीकारसंज्ञायां प्राप्तायां विशोकानां सिद्धिः उच्यते अनेन किं भवति सर्वाधिष्ठातृत्वं सर्वज्ञत्वञ्च प्राप्तं चेत् का सिद्धिर्भवति इत्युक्ते विशोकानां सिद्धिः अर्थात् सः सर्वान् शोकान् अतीत्य योगी तिष्ठति तदानीं विशोकावस्थां प्राप्नोति अतः विशोकानां सिद्धिः विशोका इति अस्या सिद्धिर्नाम एवञ्च यदा च सः सर्वभावाधिष्ठातृत्वं प्राप्नोति तदानीं सः तस्य कोऽपि भावः तस्य विरुद्धं न गच्छति कोऽपि पदार्थः कोऽपि गुणः तस्य योगिनः विरोधेन विघ्नताम् उत्पादयितुं प्रतिबन्धम् उत्पादयितुं सामर्थ्यं तस्य न भवति तदेव खलु विशोकत्वं नाम शोकः कदा भवति यदा च सर्वे भावाः अस्मद्विरुद्धाः भवन्ति प्रतिकूलाः भवन्ति कोऽपि भावः यदा प्रातिकूल्यं नाचरति तदानीं विशोकावस्था भवति विशोकसिद्धिः इत्युच्यते क्रमेण भूमिकान्तरमाह अग्रिमसोपानं किमस्ति इत्युक्ते तद्वैराग्यादपि दोषबीजक्षये कैवल्यम् अग्रिमं सोपानं कैवल्यम् एवञ्च पूर्वस्थितिः विशोकस्थितिः यतः अन्तःकरणजयः यदा भवति अर्थात् अन्तःकरणं नाम यत् सप्तरूपम् अन्तःकरणं तत् स्वकारणे यदा लीनं भवति तत्र गुणाः कर्तृत्वाभिमानं त्यक्त्वा दूरे भवन्ति तदानीं तत्र स्थितस्य योगिनः सर्वाधिष्ठतत्त्वं सर्वज्ञातृत्वञ्च समाधेः सम्भवति तदनन्तरञ्च अनुक्षणं तद्वैराग्यादपि तद्दोषबीजक्षये कैवल्यं तस्यामपि विशोकायां सिद्धौ वैराग्यं भवति तस्य तत्रापि सः न तिष्ठति किमर्थम् इत्युक्ते तदेव अन्तिमं फलं न ततोप्यधिकम् अन्तिमं फलम् अग्रे अस्ति अतः तद् ज्ञात्वा योगी विशोकायां सिद्धावपि सः वैराग्यं भजते तदा तस्मात् दोषाणां रागादीनां तद्बीजम् अविद्यादयः तस्य क्षये निर्मूलने दोषः नाम रागादयः दोषः अस्मितारागादयः दोषः तद्बीजं किं भवति अविद्या पूर्वमुक्तम् अस्माभिः अविद्या अस्मिता रागद्वेष अभिनिवेशाः इत्युक्तं खलु तत्र रागादीनां बीजं भवति मूलम् अविद्या अविद्यायाः क्षये नाशे किं भवति इत्युक्ते कैवल्यं भवति अर्थात् आत्यन्तिकी दुःखनिवृत्तिः पुरुषस्य भवति यतः चित्तगुणानां सत्त्वरजस्तमोगुणानाम् अधिकारसमाप्तौ अर्थात् तेषां परिणामसमाप्तिर्भवति ते परिणताः न भवन्ति इतः परं परिणामान् न जनयन्ति ते कारणे लीनाः भवन्ति तदानीं किमवशिष्टम् इत्युक्ते पुरुषः स्वरूपेण तिष्ठति यस्य कस्यचित् पुरस्तात् यावत्पर्यन्तं प्रतिबिम्ब आदर्शः दर्पणः भवति दर्पणे स्वात्मानं पश्यन् जीवः आत्मा पुरुषः प्रतिबिम्बम् अनुभवति यदा च दर्पणः निष्कासितः प्रतिबिम्बं गतम् दर्पणस्य सान्निध्याभावः प्रतिबिम्बं गतम् बिम्बमात्रं तिष्ठति तथा आत्मापि बुद्धिसन्निधाने
सः प्रतिबिम्बम् अनुभवति द्रष्टा भवति यदा च बुद्धिः स्वकारणलीना भवति गुणाः शनैः शनैः स्वकारणे लीना भवन्ति तदानीं द्रष्टा स्वरूपमात्रेण तिष्ठति सः किमपि न पश्यति स्वरूपमात्रेण तिष्ठति तदानीं तदेव कैवल्यं न तद्वैराग्यादपि दोषबीजक्षये अज्ञानक्षये अविद्याक्षये कैवल्यम् एवञ्च तस्मिन्नेव समाधौ स्थित्युपायमाह तत्र तादृश कैवल्यसमाधिस्थितिः इत्युच्यते स्वरूपप्रतिष्ठसन् आत्मा यस्मिन् तिष्ठति सा समाधिः तत्र किं भवति इत्युक्ते स्वाम्युपनिमन्त्रणे सङ्गस्मयाकरणं पुनरनिष्टप्रसङ्गात् अयं स्थितिः अयं कालः एतावत्पर्यन्तम् एतावद्दूरमागतस्य योगिनः कदाचित् योगप्रच्युतिः स्यात् अर्थात् योगारूढः इदानीं जातः सिद्धपुरुषः योगारूढस्य कदाचित् ईषच्युतिर्भवति चेत् सः योगभ्रष्टः भवति योगभ्रंशनमेव अनिष्टप्रसङ्गः योगभ्रंशनं कथं भवति योगात् च्युतिः कथं भवति भ्रष्टत्वं तस्य कथं भवति इत्युक्ते एतेन कारणेन केन कारणेन इत्युक्ते तत्र उपनिषत्सु कस्यां केन कया कया उपासनया कीदृशानि फलानि प्राप्यन्ते इति वर्णितमस्ति तत् तत्सर्वं मनसि निधाय सूत्रकारः कथयति केषाञ्चित् योगिनाम् उपासनाबलेन देवाः स्वर्गे नीत्वा योगिनं प्रति नानान् भोगान् भोजयन्ति तत्र नानाभोगेषु यदि योगी आसक्तस्सन् तान् भोगान् स्वीकरोति तर्हि सङ्गकारणेन पुनः तत्र विषयसङ्गः जातः सङ्गकारणेन सङ्गात् सञ्जायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः सम्भवति अतः सङ्गकारणेन स्मयकारणेन च स्मयकारण स्मयः नाम अहङ्कारः ओ मया एतत् सर्वं प्राप्तम् इति कदाचित् स्मयः भवति एवञ्च सङ्गः स्मयश्च इत्येतद्वयम् अनिष्टप्रसङ्गम् आनयति तस्मात् योगी तावत् एतावद्दूरमागत्य एतेषु वैराग्यं सम्पादयति यस्ततः एतानि फलानि प्राप्यन्ते योगिनः एतानि सर्वाणि फलानि उपभोगसाधनानि प्राप्यन्ते परन्तु तेषु उपभोगसाधनेषु सः ममतासम्पादनेन अथवा सङ्गकरणेन च तस्य विषयभोगे पतति अतः आत्मानं तत्रैव कृतकृत्यं मत्वा सः पुनः समाधौ उत्साहं न कुर्यात् पुनः भोगेषु पतति अतः तत्र कथयति एतत्सर्वं वर्जनीयम् एतत्सर्वं वर्जनीयं वर्ज्यं भवति इति सूत्रकारः कथयति स्वाम्युपनिमन्त्रणे सङ्गस्मय अकरणं सङ्गः स्मयश्च न करणीयं तदा तद्वयोः अकरणं कर्तव्यम् अकरणं नाम तद् सङ्गे सङ्गः कथञ्चित् सङ्गो वारणीयः कथञ्चित् तत्र भोगेषु स्मयः वारणीयः अर्थात् ममत्वम् अभिमानः तत्र विषयध्यानादिकं तत्र इदं मम अनुकूलम् इति भावश्च वर्जनीयः इदं मे अनुकूलम् अहमत्रैव कृतकृत्योऽस्मि अहं सर्वफलानि प्राप्तवान् प्राप्तव्यं प्राप्तोऽस्मि इति भावं सः परित्यजेत् अन्यथा पुनरनिष्टप्रसङ्गात् पुनः सः अनिष्टम् अनिष्टे पतति अर्थात् पुनः भोगेषु पतति पुनः सः समाधौ न गच्छति अपि तु लोकेषु दुःखलोकेषु समायाति इत्यर्थः किम् इदं स्वाम्युपनिमन्त्रणम् इत्युक्ते चत्वारः योगिनः भवन्ति तत्र अभ्यासवान् प्रवृत्तमात्रज्योतिः
इदानीमेव प्रकाशः अर्थात् चित्तप्रकाशः आरब्धः चित्तसत्त्वप्रकाशः आरब्धः तादृशः योगी प्रथमस्तरीयः योगी तदनन्तरं ऋतम्भरप्रज्ञः द्वितीयः यस्य विवेकः जातः ऋतम्भरप्रज्ञा उत्पन्न विवेकख्यातिः उत्पन्न अर्थात् सः प्रकृतेः स्वभावादिकं जानाति बुद्धि बुद्धेः प्रकाशनं पूर्णं जातं सः द्वितीयस्तरीयः योगी ऋतम्भरप्रज्ञावान् योगी इत्युच्यते तृतीयस्तावत् भूतेन्द्रियादिजयी यथा अस्माभिः पूर्वमुक्तं सर्वफलानि प्राप्तवान् भूतजयं प्राप्तवान् इन्द्रियजयं प्राप्तवान् अर्थात् अन्तिमक्षणे अस्ति यथा तृतीयः इदानीम् उक्तं खलु अस्माभिः भूत सर्वाधिष्ठितत्वं सर्वज्ञत्वं च प्राप्तवान् इति तादृशः भूतेन्द्रियादिजयी तृतीयः अतिक्रान्तभावनीयश्च चतुर्थः अतिक्रान्तभावनीयः भावनीयानपि पदार्थान् अतिक्रान्तः अर्थात् तदपि अतिक्रम्य अग्रे गतवान् सः तादृशफलान्यपि अतिक्रम्य अग्रे गतवान् सः अतिक्रान्तभावनीयः पदार्थः तत्र ऋतम्भरप्रज्ञस्य द्वितीयावस्थायां मधुमतीसंज्ञां भूमिकां साक्षात् कुर्वतः मधुमतीसंज्ञा इति भूमिका काचित् भवति तत्र देवाः किं कुर्वन्ति स्वर्गे स्थिताः देवाः स्वामिनः इत्युक्ते स्वर्गे स्थिताः देवाः ताम् उपनिमन्त्रयन्ति भोः आगत्य एतान् भोगान् भवान् स्वीकरोतु एते भोगाः भवदर्थमुपस्थापिताः इति दिव्यस्त्री रसायनादिकं ते प्रयच्छन्ति इति तादृशनिमन्त्रणेपि आह्वाने कृते अपि यः योगी अनेन मम सङ्गः कर्तव्यः अनेन सङ्गः मया न कर्तव्यः अत्र सङ्गः न करणीयः मया अत्र ईषदपि अनुकूलत्वभावः न करणीयः स्मयः न करणीयः इत्येवं रूपेण दूरं गच्छति स एव समाधेः अग्रे गच्छति अन्यथा सः योगारूढः सन्नपि योगभ्रष्टः जायते एवञ्च तत्र भ्रंशनस्थानं सूत्रकारः कथयति योगभ्रंशस्थानं किं भवति स्लिपरी प्लेस् स्लिपिङ्ग् प्लेस् कदाचित् अत्र स्लिप् भवन्ति जनाः अयमेव सन् इदम् आक्सिडेण्ट् झोन् इत्युच्यते खलु आक्सिडेण्ट् झोन् इति क्वचित् स्थापयन्ति मार्गेषु आरक्षकाः तथैव एतदेकं सर्वफलप्राप्तौ तेषु फलेषु यः सङ्गः स्मयश्च भवति तद् भ्रंशस्थानम् इति सूत्रकारः निरूपयति अनिष्टप्रसङ्गात् अस्यामेव फलभूतायां विवेकख्यातो पूर्वोक्त संयम व्यतिरिक्त उपायांतरमाह क्षण तत्रैव उपायांतरं कथयति किञ्चित् विवेकख्याति प्राप्तनन्तरं किञ्चित् उपायांतरं कथयति येन कैवल्ये आनुकूल्यं भवति क्षणतत्क्रमयोः संयमात् विवेकजं ज्ञानम् विवेकांतरम् एतत् पूर्वं तावत् विवेकांतर पूर्वम् उपायांतरम् उक्तम् इदानीम् उपायांतरम् उच्यते क्षणः सर्वान्त्यः कालावयवः तत् क्षणः नाम एकं वर्षं सप्त मासः सप्ताहः दिनं होरा क्षणः क्षणः नाम कालस्य कालगणनायां सर्वान्त्यः कालावयवः अत्यन्तं सूक्ष्मकालावयवः क्षणः इत्युच्यते तस्याः तस्यापि सूक्ष्मः अवयवः कलाः कला इत्युच्यते एवञ्च यस्य पुनः कलाभेदेन विभक्तुं न शक्यते तादृशः अन्त्यक्षणः स्वीकर्तव्यः तत्रापि तथाविधानां कालक्षणानां यः क्रमः तत्रापि क्षणेष्वपि कलाः परिगणय्य तत्र यः क्रमः अस्ति पूरापर्यभागः अस्ति तादृशभागेषु यः संयमं करोति सः विवेकं प्राप्नोति कथं विवेकं प्राप्नोति इत्युक्ते अयं कालक्षणः अमुष्मात् कालक्षणात् उत्तरः अयं पूर्वपूरः इत्येवं क्रमेण अतिसूक्ष्मस्थले अतिसूक्ष्मेपि कालक्षणक्रमे यदा साक्षात्कारं करोति तदा सूक्ष्मतमसूक्ष्मतरसूक्ष्मतम महदादिष्वपि सः साक्षात्कारं प्राप्नोति तेन महत् अर्थात् महत्तत्त्वस्य बुद्धित आत्मनश्च पुरुषस्य च भेदं विवेकख्यातिं सः प्राप्तुं शक्नोति एवञ्च काल यथा देशेषु
सूक्ष्मतमेषु देशेषु संयमं कृत्वा विवेकख्यातिं प्राप्नोति तथा कालेष्वपि संयमं कृत्वा विवेकख्यातिं प्राप्तुं शक्नोति इत्यर्थः अस्यैव संयमस्य विषय विवेकोपक्षेपणायाः एवञ्च एतेन किं भवति अन्ततो गत्वा जाति क्षण देश लक्षण जाति लक्षण देशैः अन्यतानवच्छेदात् तुल्ययोस्ततः प्रतिपत्तिः तत्र पदार्थानां भेदहेतवः त्रयः भवन्ति यथा जातिः लक्षणं देशश्च जाति इति उदाहरणं किम् इदानीं यं गौः यं महिषी इति जातिभेदेन पदार्थानां भेदः क्रियते आकारविशेषं गृहीत्वा अयं पदार्थः अन्यजातीयः अयं पदार्थः अन्यजातीयः जातिं गृहीत्वा वयं भेदं पश्यामः यथा स्त्री पुरुषः इयं स्त्री इयं पुरुषः इति आकारं स्वीकृत्य जातिं गृहीत्वा जातिद्वारा पदार्थभेदः क्रियते अस्माभिः क्वचित् भेदहेतुः जातिः कदाचित् जात्यातुल्यत्वं भवति द्वौ नरौ द्वौ द्वयोर्मनुष्ययोः भेदः स्त्री पुरुषश्चेत् द्वयोः पुरुषयोः तावत् जात्यातुल्यत्वमस्ति जात्या समानौ तयोः भेदः कथं गृहीतव्यः इत्युक्ते तदानीम् अयं श्वेतः अयम् अयम् अयं पुरुषः श्वेतः अयं कृष्णः अयं वानरः अयं वा अयम् अयं पुरुषः उन्नतः अयं लघुः वामनः इत्येवं क्रमेण आकारवर्णभेदादिना अस्माभिः पुरुषयोः एकजातीयोः पुरुषयोः भेदः दृश्यते एवञ्च लक्षणभेदः अयं तृतीयः भेदः इति लक्षणमपि समानं भवति चेत् द्वयोः द्वयोः पुरुषयोः जातिरपि समान अर्थात् मनुष्यजाति द्वौपि श्वेतवर्णीयौ द्वौपि समान परिमाणौ यथा तावत् यमलयोर्मध्ये भेदः गृहीतुं न शक्यते तदानीं किं करणीयम् इत्युक्ते देशभेदेन एकः अस्मिन् भागे तिष्ठति अपरः अपरस्मिन् भागे तिष्ठति वामभागे तिष्ठन् कश्चित् दक्षिणभागे तिष्ठन् कश्चित् तयोः देशभेदेन भेदग्रहणम् अर्थात् जात्या भेदग्रहणं जात्या अभिन्नयोः तुल्ययोः लक्षणाभ्यां भेदग्रहणं लक्षणेनापि तुल्ययोः देशेन भेदग्रहणम् इति क्रमः लोके दृष्टः यत्र पुनः एतादृशदेशभेदोऽपि नास्ति अर्थात् पदार्थभेदः कोऽपि तत्र न भवति तादृशपरमाणु सूक्ष्मयोः परमाणोः विषये जातिभेदोऽपि नास्ति लक्षणभेदोऽपि नास्ति देशभेदः एकस्मिन्नेव देशे द्वौ परमाणु तिष्ठतः तदानीं तयोर्विषये कथं भेदः ज्ञातव्यः इत्युक्ते तत्र सूक्ष्मतम विवेकेन यः योगी तादृशान् भेदानपि द्रष्टुं शक्नोति यथा तादृशान् भेदान् तयोर्मध्ये अपि भेदं द्रष्टुं शक्नोति विवेकं प्राप्तुं शक्नोति कृतसंयमस्य भेदेन ज्ञानम् उत्पद्यते तदा अभ्यासात् सूक्ष्माण्यपि इतराणि तत्त्वानि सः भेदेन ज्ञातुं शक्नोति ततः प्रतिपत्तिर्भवति भेदप्रतिपत्तिर्जायते ततः विवेकख्यातिर्जायते इत्यर्थः एवञ्च विवेकख्यातेः उपायाः नाना भवन्ति कालसूक्ष्मभेदे भेदग्रहणेनापि अथवा देश जातिलक्षणभेदे देशैरपि अन्यथा अनवच्छेदात् अर्थात् भिन्नत्वज्ञानाभावात् तुल्ययोः समानयोः मध्ये संयमं यः करोति तत्रापि भेदप्रतिपत्तिर्जायते सूक्ष्म उपायेन तत्र भेदः अवधारयितुं यत्र न शक्यते तत्र संयमात् भवत्येव भेदप्रतिपत्तिः विवेकप्रतिपत्तिः एवं सूक्ष्माणां तत्त्वानाम् उक्तस्य विवेकज्ञानस्य संज्ञाविषयस्वाभाव्यम् अर्थात् एतेन किं भवति एतादृशविवेकज्ञानेन किं कीदृशं फलं भवति इति अग्रे वदति वस्तुतः एतत् पश्यन्तु एतत् अत एव अस्माकं प्राचीनैः ज्योतिर्विद्भिः कालगणनायां महान् कालः व्यतीतः अर्थात् सूक्ष्मतम
क्षणादीनां भेदग्रहणे तेषां तत्र शास्त्र ज्ञाने शास्त्र ज्ञानपूर्वकं तद्भेदग्रहणे तेषां प्रवृत्तिरासीत्। एवमेव ग्रहाणां दूरे स्थितानां सूक्ष्म सूक्ष्मतम ग्रहाणामपि मध्ये सलक्षणानां ग्रहाणां मध्ये अपि भेदग्रहणाय ते हि महान् प्रयासः कृतः। एतत् सर्वं योग योग एव योग योग योगमार्ग एव एतत् सर्वम्। अर्थात् अस्माकं बहूनि शास्त्राणि योगमार्गमेव अनुष्ठातुं प्रयतन्ते। तत्र सूक्ष्माणां तत्त्वानां उक्तस्य विवेकजन्यज्ञानस्य संज्ञाविषयस्वाभाव्यं व्याख्यातुम् अह का संज्ञा भवति कीदृशो विषयः कीदृशः क्रमः तत्र भवति इति दर्शयितुं तत्र सूत्रं कथयति। तारकं सर्वविषयं सर्वथा विषयं अक्रमं चेत् विवेकजं ज्ञानम्। एतादृशं विवेकख्यातिः या भवति कीदृशं भवति विवेकख्याति कीदृशी भवति इत्युक्ते तारकं तस्य संज्ञा एषा तारकमिति संज्ञा। किमर्थं तारकमिति संज्ञा तारयति संसारसागरात् तारयति ज्ञानम् इति तारकमिति अस्य नाम। तारकसंज्ञा सर्वविषयं सर्वाणि तत्त्वानि महदारिदिन तत्त्वानि सः अत्र विषयः तस्मात् सर्वविषयकम् अस्ति इति ज्ञानम्। अनन्तरं सर्वथा विषयम् अर्थात् स्वभावश्चास्य सर्वथा विषयत्वं सर्वाभिरवस्थाभिः एते परिणामाः गृहीताः। अर्थात् सर्वथा विषयत्वं नाम सर्वप्रकारेण विषयाः गृहीताः सर्वाभिः अवस्थाभिः एते प्रकाराः गृहीताः। केवलं सर्वज्ञानत्वं न सर्वविषयकत्वं नास्ति सर्व अवस्थासु नाम वर्तमानविषयकमपि वर्तमानविषयमपि ज्ञानं भूतभविष्यादि सर्वावस्थापन्नवस्तूनां ग्रहणं करोति तस्मात् सर्वथा विषयकम्। पुनश्च अक्रमम् अक्रमम् इत्युक्ते तत्र क्रमो नास्ति नानावस्थापरिणतस्य आत्मस्वभावग्रहणेन अस्य क्रमो नास्ति। अर्थात् क्रमेण भवति चेत् क्रमशः तत्र सर्वं ज्ञायते सर्वं युगपदेव ज्ञायते इत्यर्थः। परन्तु अक्रमं यदा भवति सर्वं युगपदेव ज्ञायते इत्यर्थः। यथा च वयम् एकां दिशम् आरभ्य दिशं दिशान्तरपर्यन्तमपि दिगन्तरपर्यन्तमपि नेत्राभ्यां वयं जगत् पश्यामः तदानीं क्रमेण पश्यामः सर्वं पश्यामः क्रमेण पश्यामः। यथा च वयं सर्वान् विषया सर्वान् कक्षायां विद्यमानान् सर्वान् पश्यामः क्रमशः पश्यामः एव सर्वानपि पश्यामः परन्तु क्रमेण पश्यामः। यदा च क्रमेण पश्यामः युगपन्न पश्यामः इत्यर्थः। परन्तु अत्र युगपदेव सर्वविषयकत्वम् अस्ति। एकम् इदं तारकम् एकज्ञानम् एकख्यातिः द्वितीयं सर्वविषयकं सर्वथा विषयकं सर्वाभिः अवस्थाभिः सह एकैकं विषयं जानाति गृह्णाति अक्रमञ्च युगपदेव सर्वग्रहणात् गृह्णाति इत्यर्थः। एवञ्च एतादृशं विवेकजं ज्ञानं यदस्ति तद्विवेकं ज्ञानम् इदानीं प्राप्तं विवेकख्यातिः प्राप्ता। अस्माच्च विवेकजात् तारकाख्याज्ञानात् किं भवति इति चेत् सत्त्वपुरुषयोः शुद्धिसाम्ये कैवल्यम् अन्तिमं फलमः। अन्तिमं फलं किमस्ति इत्युक्ते सत्त्वपुरुषौ उक्तलक्षणौ अर्थात् सत्त्वं बुद्धि पुरुषः उक्तलक्षणः पुरुषः निर्विकारः निर्लेपः पुरुषः तयोः शुद्धिसाम्यं भवति। इदानीं शुद्धिसाम्यं नाम सत्त्वस्यापि शुद्धिर्भवति पुरुषस्यापि शुद्धिर्भवति। सत्त्वस्य शुद्धिर्नाम कीदृशी शुद्धिः सत्त्वम् एतावपर्यन्तं बुद्धिरूपं तत्त्वं किं चिन्तयति आत्मनि सा कर्तृत्वम् अभिमानेन पश्यति अहमेव कर्ता इति। इदानीम् अहमपि गतं कर्तापि गतः किमपि नावशिष्यते सर्वे गुणाः कारणे लीनाः। यदा च सर्वकारण सत्त्वस्य स्वकारण अनुप्रवेशः भवति खलु स्वकारणे प्रकृतौ प्रवेशः यदा सत्त्वस्य भवति तदानीं शुद्धिः जाता तस्य। अर्थात् सत्त्वस्य सर्वकर्तृत्वाभिमानं निवृत्य स्वकारण अनुप्रवेशः स्वकारणे प्रकृत्यादौ प्रकृतौ
अनुप्रवेशः तत्र शुद्धिर्जाता यदा च सत्त्वस्य शुद्धिर्जाता पुरुषस्य शुद्धिर्भवत्येव किमर्थम् उपरिचरित उपचरित भोगाभावः एतावत्पर्यन्तं सत्त्वस्य सन्निधानमात्रेण बुद्धेः सन्निधानमात्रेण पुरुषस्य भोगः अनुभूतः सः उपचरित भोगः अर्थात् बुद्धिसान्निध्यकारणतः प्राप्तः भोगः इदानीं नष्टः भोगाभावः प्राप्तः एष ये भोगाभावयो आत्मनः शुद्धिः भोक्तृत्वाभावैव आत्मनि भोक्तृत्वाभागये भावैव शुद्धिः इदानीम् इदानीं पुरुषः तिष्ठति भोक्तृत्वं नष्टं सत्त्वं प्रकृतौ प्रविष्टं तत्र कर्तृत्वं नष्टम् एवञ्च कर्तृत्वभोक्तृत्वरूप संसारकारणीभूतगुणयोः धर्मयोः नाशः जातः एषैव सत्त्वस्यापि शुद्धिः पुरुषस्यापि शुद्धिः सत्त्वे अर्थात् बुद्धौ कर्तृत्व अभिमानः एव संसारस्य कारणं तदभावः इदानीं जातः तदेव शुद्धिः सत्त्वस्य पुरुषस्य शुद्धिः पुरुषस्य एतावत्पर्यन्तं भोक्तृत्वं प्राप्तं बुद्धिसान्निध्येन इदानीं भोक्तृत्वं नष्टं किमर्थं बुद्धिः नष्टा तस्मात् पुरुषस्य शुद्धिरायातः एवं द्वयोरपि समानायां शुद्धौ पुरुषस्य कैवल्यम् उपद्यते पुरुषः केवलं तिष्ठति शुद्धिः सत्त्वं तावत् स्वतारणलीनं तेन कारणेन पुरुषः केवलं तिष्ठति तदेव कैवल्यं तदेव मोक्षो भवति इत्यर्थः एवञ्च एतावत्पर्यन्तं नाना मार्गैः नाना उपायैः मोक्षमार्गः दर्शितः तत्र मध्ये याश्च सिद्धयः उक्ताः ये च नाना उपायाः उक्ताः नाना उपायेषु नाना फलान्यपि उक्तानि तत्सर्वमपि योग योगिनां नाना अधिकार अधिकारे स्थितानां योगिनाम् अर्थात् भिन्नाः भवन्ति योगिनः तेषां स्वभावोऽपि भिन्नः अर्थात् तादृशानां विभिन्न अधिकारिणां योगिनां नाना उपायैः मोक्षमार्गप्राप्तिः इति मोक्षप्राप्तिः दर्शयितुं नाना उपायाः उक्ताः एकः उपायः सर्वेषाम् इति न भवति एकस्य एकः उपायः अन्य योगिनः अन्यः उपायः अन्यस्य योगिनः अन्यः उपायः इत्येवं क्रमेण तत्र नाना उपायाः सम्भवन्ति इत्यर्थः तेन अन्ततो गत्वा फलं तावदेकमेव मोक्षः भवति इत्यर्थः तदेवम् एतावत्पर्यन्तम् अस्मिन् पादे केन क्रमेण के विषयाः निरूपिताः इति सङ्गृह्य भाष्यकारः निरूपयति तदेवम् अन्तरङ्गं योगादित्रयम् अभिधाय पूर्वपादे यमनियम आसनप्राणायामप्रत्याहारः इति पञ्च योगाङ्गानि निरूपितानि इदानीं समाधेः अन्तरङ्गभूतानि यानि योगाङ्गानि ध्यानधारणा समाधिः इति त्रीणि योगाङ्गानि अत्र निरूपितानि योगत्रयं योगाङ्गत्रयम् अभिधाय तस्य च संयमसंज्ञां कृत्वा संयमः इति तस्य नाम ध्यानधारणा धारणाध्यानसमाधीनां संहत्य क्रियमाणानां योगाङ्गानां संयमः इति नाम कस्मिन् कस्मिन् विषये संयमः क्रियते चेत् किं किं फलम् इति दर्शयितुं सः संयमस्य विषयप्रदर्शनार्थं परिणामत्रयम् उपाद्य परिणामत्रयं दर्शयति प्रथमं तत्र कथं परिणामः भवति सत्त्वादीनाम् इत्युक्त्वा परिणामत्रयं दर्शयित्वा संयमबलोत्पद्यमानाः पूर्वान्तपरान्तमध्यभावाः पूर्वान्तपरान्तमध्यभावाः सिद्धिः उपदर्श्य तेन बलेन संयमबलेन उत्पद्यमानाः भवन्ति पूर्वान्त अर्थात् मरणात् पूर्वम् उपयुज्यमानाः अनन्तरं परान्तं शरीरानन्तरम् उत्पद्यमानाः शरीरत्यागानन्तरम् उत्पद्यमानाः मध्यभवाश्च सिद्धिः उपदर्श्य समाध्यभ्यासयो उत्पत्तये समाधीनाम् अभ्याससम्पादनाय बाह्याः भुवनज्ञानादिरूपाः सर्वभुवनज्ञानं जायते इत्यादि सिद्धयः उक्ताः बाह्याः ताः सिद्धयः आभ्यन्तराः अर्थात् कायव्यूहादिज्ञानरूपाः कायस्य कायव्यूहस्य ज्ञानम् अन्तरङ्गस्य ज्ञानम्
बुद्धेर्ज्ञानम् इति क्रमेण अंतर अभ्यंतराः सिद्धयः कायव्यूहादि ज्ञानादि रूपाः सिद्धयः प्रदर्श्य समाध्युपयोगाय इन्द्रिय समाध्युपयोग साक्षात् समाधेः उपयोगाः उपयुक्ताः भवन्ति एतादृशाः सिद्धयः के काः इन्द्रिय इन्द्रियजयः प्राणजयः इत्यादिकम् परमपुरुषार्थसिद्धये यथाक्रमम् अवस्थासहित भूतजयेन्द्रिय सत्त्वजय उद्भवाश्च व्याख्याय विवेकज्ञानोत्पत्तये तान्स्तान् उपान् उपायान् उपदिश्य विवेकज्ञानार्थं ये अपेक्षिताः उपायाः इदानीमेव अस्माभिः उक्तं विवेकज्ञानार्थं काले कालक्षणेषु अनन्तरं सूक्ष्मसूक्ष्मतमेषु पदार्थेषु संयमकरणेन कथं विवेकज्ञानं जायते बुद्धेः संयमकरणेन कथं विवेकज्ञानं जायते इत्येवं क्रमेण तान्स्तान् उपायान् उपन्यस्य अन्ततो गत्वा तारकं जायते इत्युक्तं तारकस्य सर्वसमाध्यवस्थापर्यन्तभवस्य स्वरूपम् अभिधाय तारकज्ञान विवेकख्यातेः तारकं स्वरूपम् अक्रमं सर्व अक्रमं अनन्तरं तस्य सर्वविषयं सर्वथा विषयम् अक्रमं चेति स्वरूपम् उक्त्वा स्वरूपम् अभिधाय तत्समापत्तेः कृताधिकारस्य चित्तसत्त्वस्य स्वकारणानुप्रवेशात् चित्तस्य सत्त्वमस्ति सत्त्वगुणः स्वकारणं यदा प्रकृतिं प्रविशति तदानीं कैवल्यम् उत्पद्यते इत्यभिहितम् इति निर्णीतः विभूतिपादस्तृतीयः एवं रूपेण विभूतितीयपादः व्याख्यातः इति धारेश्वरभोजदेवविरचितायां राजमार्तण्डाभिधायां पातञ्जलवृत्तौ विभूतिपादस्तृतीयः इति समाप्तौ अत्र एकेपि जिज्ञसन्ति ते प्रश्नान् प्रष्टुमर्हन्ति एतावता प्रबन्धेन समाधिपादः विभूतिपादः समाप्तः इतः परं कैवल्यपादः नमांसि आचार्य एकः प्रश्नः अस्ति परिणामशब्दस्य अर्थः मया सम्यक् न अवगम्यत अथ स शब्दः कार्यस्य पर्यायवाची शब्दः अस्ति वा कारणे लय भवति इत्युक्ते कार्यं न भवति परिणाम तस्य अर्थः तदेव अस्ति वा यथा तन्तुपटस्य पटयोः सम्बन्धे यदि पटं न भवति पटं न जायते स तन्तो एव तिष्ठति तदेव परिणामस्य उदाहरणम् अस्ति वा लयस्य वस्तुतः कार्यशब्देन साङ्ख्येषु व्यवहारो नास्ति कार्यस्य किमर्थमिति चेत् कार्यं तावत् अपूर्वमेव उत्पद्यते इति नैयायिकवैशेषिकाणां वादः तन्तुभ्यः जायमानः पटः पूर्वं कुत्रापि नास्ति नूतनः एव अभिनव एव अभिनवमेव किञ्चित् कार्यं जायते इति ते कथयन्ति अत एव परिणामशब्देन उच्यते परिणामः नाम पूर्वस्य कारणस्यैव उपादानस्यैव परिणामः अर्थात् धर्मान्तरप्राप्तिर्वा लक्षणान्तरप्राप्तिर्वा अवस्थान्तरप्राप्तिर्वा एषैव परिणामः कदाचित् वस्तुनः धर्मान्तरप्राप्तिः यथा क्वचित् अस्माभिः क्वचित् धर्मान्तरप्राप्तिर्भवति क्वचित् अवस्थान्तरप्राप्तिर्भवति तन्तूनां पश्यन् तन्तूनां किञ्चित् धर्मान्तरप्राप्तिः कापि न भवति अवस्थान्तरप्राप्तिः पूर्वम् एकविधा अवस्था आसीत् तन्तूनाम् इदानीम् आतानवितानभेदे आकारेण तन्तूनां स्थित्या पटः जायते एवञ्च केवलं तत्र किं जातम् अवस्थान्तरप्राप्तिः जाता क्वचित् धर्मान्तरप्राप्तिर्भवति यथा क्षीरं दधि जायते तत् धर्म एव परिवर्तितः क्षीरे यः धर्मः सः धर्मगतः अन्यः धर्मः आयातः एवञ्च अवस्थान्तरप्राप्तिः क्वचित् धर्मान्तरप्राप्तिः क्वचित् लक्षणान्तरप्राप्तिः
यथा तिलेषु तैलं किञ्चित् भवति तत्र तत् लक्षणं परिवर्तितम् इदानीं तत् लक्षणं तैलं धाराकारेण प्रवहति पूर्वं तथा नासीत् एवञ्च एवं रूपेण यत् परिवर्तनं दृश्यते धर्मिणि परिवर्तनं तदेव परिणामः इत्युच्यते कार्यमिति किमपि नास्ति अत्र परिणामः एव यथा भवत्या उक्तं परिणाम कार्यमेव परिणामशब्देन अत्र उच्यते उत्पादनपरिणामः इति शब्देन उच्यते यदा च परिणामः स्वावस्थां त्यजति साकारं त्यजति स्वलक्षणं स्वधर्मं वा त्यजति तदानीं पुनः कार्यकारणमेव अवशिष्यते यथा तन्तुमात्रम् अवशिष्यते तदेव लयः परिणामस्य लयः धन्यवादः आचार्य मम चित्रं तत्र दुष्टम् इति मन्ये इदानीं मया चित्रं यत् क्रीतं तत्र सम्यक् न निर्देशितं मया हरि ओम् आचार्य तत्र एकदेशिस्थयोः शुक्लयोः पार्थिवयोः परमाणोः इति काचित् पङ्क्तिरासीत् तत्र एकदेशिस्थयोः इति विषये किञ्चित् जिज्ञासा अस्ति कारणम् एकस्मिन्नेव देशे वस्तुद्वयं समानकाले भवितुं नार्हतः खलु नाम टु थिङ्ग्स् केनाट् आक्युपै सेम् प्लेस् एट् सेम् टैम् इति प्राथमिकभौतशास्त्रे अस्ति अतः एकदेशिस्थयोः इत्यस्य अभिप्रायः कः इति जिज्ञासा वस्तुतः परमाणुविषये एकदेशस्थितत्वं पश्यन्तु परमाणवः ये भवन्ति खलु ते अतिसूक्ष्मः भवन्ति अतिसूक्ष्मत्वात् क्षणभेदेन कुत्र कुत्र कः तिष्ठति इति वक्तुं न शक्यते तावता वेगेन तेषां चलनं भवति तदानीं समानजातीयोः समानलक्षणयोः लक्षणाभ्यां जातिभ्यां जात्यातुल्ययोः परमाणौ जात्यातुल्यौ अनन्तरं लक्षणेनापि तुल्यौ देशेनापि तुल्यौ यतः एकस्मिन्नेव दिने एकस्मिन् क्षणे न तिष्ठतः इति अहमपि न जानामि परन्तु क्षणभेदेन देश समानदेशे तिष्ठतः तादृशं लवभेदं वयं ग्रहीतुं न शक्नुमः एकस्मिन्नेव देशे एषः अपि परमाणु तिष्ठति सोपि अन्यः परमाणुपि तिष्ठति तादृशभेदं वयं ग्रहीतुं न शक्नुमः यतः क्षणभेदेन तिष्ठन्ति एकः आगच्छति पुनः परमाणान्तरम् आगच्छति पुनः अपरः आगच्छति पुनः परमाणान्तरम् आगच्छति परन्तु तावता लवभेदेन वयं ग्रहीतुं न शक्नुमः अतः तत्र एक एव परमाणु तिष्ठति इति भावः भवति भवान् सूक्ष्मेक्षकयन्त्रेणापि पश्यतु एक एव परमाणुः स्थिरः अस्ति इति भासते परन्तु सः एकः परमाणुः नास्ति परमाणु प्रतिक्षणं परमाणुः भिद्यते उदाहरणं पश्यतु अस्माकं शरीरे एव जीवकणाः प्रतिक्षणं एकस्मिन्नेव देशे भिद्यन्ते ते चलन्ति निरन्तरं तथापि ज्ञायते वा अस्माकं न ज्ञायते एवञ्च देशभेदेन वस्तुतः एकस्मिन्नेव देशे बहवः परमाणवः कालभेदेन तिष्ठन्ति तेषां भेदज्ञानमेव न भवति अस्माकं तथा ग्रहीतव्यम् इति मम चिन्तनम् यथा देशविशेषे द्वयोः स्थानं तु भवता उक्तरीत्या न शक्यते इतः परमाणूनामपि एक्सिस्टेन्स् अस्ति इति मत्वा प्रश्नः कृतः परन्तु एवम् अत्यन्तं सञ्चारित्वधर्मात् तथा किञ्चित् अङ्गीकरणीयं स्यात् सञ्चारित्वधर्मात् अङ्गीकर्तव्यमिति मम तथैव भाति यतः वस्तुतः वैशेषिकाणां मते ते परमाणोः दिग्भेद एव नाङ्गीकृतः दिग्भेदेव नाङ्गीकृतः अतः सर्वदेशावच्छेदेन परमाणुद्वयस्य परमाणुद्वयसंयोगः भवति तेषां मतमस्ति तत् कथं भवति इति अहमपि न जानामि अतः तेषाम् अवयव अभावात् दिग्विशेषसम्बन्धाभावाच्च एकदेशस्थितत्वं वैशेषिकमतेन उपपद्यते परन्तु साङ्ख्यमतेन नोपद्यते गृहीतं वा वैशेषिकमते कथं भवति इति एकस्य परमाणोः दश दिशः न भवन्ति अवयवाः अपि न तेन कारणेन अन्यपरमाणुना सह एकस्य परमाणोः सम्बन्धः सर्वदेशावच्छेदेन भवति तत्
तदानीं कथं एकदेशे तेषां स्थितिः अङ्गीकर्तव्या भवति तयोः स्थितिः अङ्गीकर्तव्या भवति अन्यथा कथं संयोगः परमाणुद्वयस्य दिग्भेदः नास्ति चेत् देशभेदोऽपि नास्ति इति वक्तुं न शक्यते नास्ति नास्ति दिग्भेद एव देशभेदे कारणम् अतएव एकस्य परमाणुः सर्वादे सर्वदेशावच्छेदेन अन्यपरमाणुसम्बन्धः सम्बन्धः अपेक्षितः इति कथयन्ति अन्यथा बहवः परमाणवः संयुक्ताः स्युः एकस्य परमाणुः अस्मिन् अस्यां दिशि एकः परमाणुः संलग्नः अपरस्यां दिशि अन्यः परमाणुः संलग्नः इति वक्तुमेव न शक्यते तेषां मते यतः ते तथा अङ्गीकुर्वन्ति सर्वदेशावच्छेदेन एकस्य परमाणुः अपरपरमाणुना सम्बन्धः इति कथयन्ति तदानीं देश एव देशभेद एव नास्ति तयोः वैशेषिकमते देशभेदो नास्ति साङ्ख्यमते तथा नास्ति वस्तुतः अत एव अस्माभिः एवं रूपेण वक्तव्यं निरन्तरं सञ्चरमाणयोः द्वयोः मध्ये भेदः एव गृहीतुं न शक्यते सर्वदेश एकदेशापन्नत्वात् क्षणभेदेन अस्ति तत् तयोः इत्यर्थः अस्तु आचार्य प्रणामः अस्तु तर्हि नमो नमः।